अथर्ववेदे अष्टमाष्टके द्वितीयोऽध्यायः। ये यज्ञेन दक्षिणया समक्ता इन्द्रस्य सख्यममृतत्वमानश तेभ्यो भद्रमङ्गिरसो वो अस्तु प्रतिगृह्णीतमानवम् सुमेधसः य उदायन् पितरो गोमयम् वस्मृतेनाभिन्दन् परिवत्सरे बलम् दीर्घायुत्वमङ्गिरसो वो अस्तु प्रतिगृह्णीतमानवम् सुमेधसः यर्तेन सूर्यमारोहयन् दिव्यप्रथयन् पृथिवीम् मातरम्बि सुप्रजास्त्वमङ्गिरसो वो अस्तु प्रतिगृह्णीतमानवम् सुमेधसः अयन्नाभा वदति वल्कुवो गृहे देवपुत्रा ऋषयस्तच्छृणोतन सुब्रह्मण्यमङ्गिरसो वो अस्तु प्रतिगृह्णीतमानवम् सुमेधसः विरोवास इदृषयस्त इद्गम्भीरवेपसः ते अङ्गिरसः सूनवस्ते अग्नेः परिजज्ञिरे ये अग्नेः परिजज्ञिरे विरोपासो दिवस्परि नवग्वोनुदशग्वो अङ्गिरस्तमः सचा देवेषु मंहते इन्द्रेण युजानिसृजन्त वाघतो व्रजङ्गो मन्दमश्विनम् सहस्रम् मेदलतो अष्टकर्ण्या अश्रवो देवेष्वक्रत प्रणोनञ्जायतामयम् मनुस्तोक्मे एव रोहतु यः सहस्रम् शताश्वम् सव्यो दानाय मंहते न तमश्नोति कश्चन दिव इव सान्वारभम् सावर्ण्यस्य दक्षिणामि सिन्धुरिव पप्रथे उत दासा परिविशे स्पत्तिष्ठी गोपरीणसा यदुस्तुर्वश्च मामहे सहस्रदाग्रा मणिर्मारिषन्मनुः सूर्येणास्य यतमानैतु दक्षिणा सावर्णेर्देवाः प्रतिरन्तायुर्यस्मिन्नश्रान्ता असनामवाजम् परावरो ये दिधिषन्ताभ्यम् मनुप्रेतासो जनिमा विवस्वतः यया धैर्येण हुष्यस्य बर्हिषि देवा आसते ते अधिब्रुवन्तु नः विश्वाहि वो नमस्यानि वन्द्यानामानि देवा उत यज्ञियानि वः ये स्थजाता अदितेरद्भ्यस्पर्ये पृथिव्यास्ते म इह श्रुताहवम् येभ्यो मातामिथुमत्पिन्नते पयः पीयूषन्द्यौरदितिरद्रिपर्हाः उक्थशुष्मान् वृषपरान् स्वप्रशस्तान् आदित्याम् अनुमदा स्वस्तये ऋचक्षसो अनिमिषन्तो अर्हणाः बृहद्देवासो अमृतत्वमानशुः ज्योतिरथा अहिमाया अनागसो दिवो वर्ष्माणम् वसते स्वस्तये सम्राजो ये सुवृतो यज्ञमाययुरपरिष्कृतादथिरे दिविक्षयम् ताम् आविवासनमसा सुभक्तिभिर्महो आदित्याम् परितिम् स्वस्तये को वस्तोमम् राजति यञ्जुजोषथ विश्वे देवासो मनुषो यतिष्ठन को वोध्वरन्तु विजाता अरङ्करद्यो नः पर्षदत्यम् स्वस्तये येभ्योऽत्राम् प्रथमामाये ये मनुः समिद्धाग्निर्मनसा सप्तहोतृभिः न आदित्या अभयम् शर्म यच्छत सुगानः कर्त सुपथाः स्वस्तये य ईशिरे भुवनस्य प्रजेतसो विश्वस्य स्थातुर्जगतश्चमन्तवः तेनः कृतादकृतादेन सस्पर्यत्यादेवासः पिप्रता स्वस्तये हरेष्मिन्द्रम् सुहवम् हवामहेम् होमुजम् सुकृतम् दैव्यञ्जनम् अग्निम् मित्रम् वरुणम् सातये भगन्द्या वा पृथिवी मरुतः स्वस्तये सुत्रामाणम् पृथिवीन्द्यामनेहसम् सुशर्माणमदितिम् सुप्रणीतिम् दैवीन्नावम् स्वरित्रामनागसमस्रवन्ते मारुहेमा स्वस्तये विश्वे यत्रा अधिवोचतोतयेत्रा यध्वन्नो दुरेवाया अभिकृताः सत्यया वो देवहोद्याहुवेम शृण्वतो देवा अवसे स्वस्तये अपामेवामपविश्वामनाहुतिमपारादिम् दुर्विदत्रामघायतः
आरेदे एवाद्वेषो अस्मद्युयोतनोरुणः शर्म यच्छता स्वस्तये अरिष्टः समर्थो विश्व एदते प्रजाभिर्जायते धर्मणस्परे यमादित्यासो न यथा सुनीतिभिरति विश्वानि दुरिता स्वस्तये यन्दे वासोऽवथवाजसातौ यम् शूरसाता मरुतो हिते धने प्रातर्यावाणम् रथमिन्द्रसारसि वरिष्यन्तमारुहेमा स्वस्तये स्वस्ति नः पथ्या सुधन्वसु स्वस्त्या अप्सुर्जने स्पर्वति स्वस्ति नः पुत्रकृथेषु योनिषु स्वस्ति राजे मरुतो दधातन स्वस्ति लिद्धि प्रपथे श्रेष्ठारेक्णस्पत्यभिया वाममेति सा नो अमासो अरणे निपातु स्वावेशा भवतु देवगोपा एवाप्रते सूनुरविवृधत्वो विश्व आदित्या अदिते मनीषे ईशानासो नरो अमर्त्येनास्ता विजनो दिव्योगयेन कथा देवानाम् कतमस्य जामनि सुमन्तु नाम शृण्वताम् मनामहे को मृडातिकतमो नो मयस्करत्कतमभूति अभ्याववर्तते कृतोऽयन्ति क्रतवो हृत्सुधीतयो वेनन्द्यवेनाः पतयन्त्यादिशाः न वर्तिता विद्यते अन्येभ्यो देवेषु मे अधिकामाः अयम् सदा नरावाशंसम् भूषणमगोह्यमग्निम् देवेत्थमभ्यर्थसे गिरा सूर्यामासा चन्द्रमसा यमन्ति वित्रितम् वातमुषसमक्तुमश्विनाः कथा कविस्तु वीरवान् कया गिरा बृहस्पतिर्वा बृहते सुवृत्तिभिः अज एकवात्सुहवेभिरक्वभिरहि शृणोतु बुद्ध्यो हवेमने तर्कस्य वादिते जन्मनि मृते राजानामित्रावरुणा विवाससि अतोऽर्तपन्थाः पुरुरथो अर्यमा सप्तहोताविषु रूपेषु जन्मसु तेनो अर्वन्तो हवनश्रुतो हवम् विश्वे शृण्वन्तु वाजिनोऽमितद्रवः सहस्रसा मेधसा आतामिवत्मना महो येथनम् समिधेषु जभ्रिले प्रभो वायुम् रथयुजम् पुरम् धिम् स्तोमैः कृणुद्धम् सख्याय भूषणम् ते हि देवस्य सविदुः सवेमविक्रतुम् सदम् ते सचितः सचेतसः 3,700 महीरपो वनस्पतीन् पर्वताम् अग्निमूतये कृशानुमस्त्रम् दिश्यम् सधस्थ आरुद्रम् रुद्रेषु रुद्रियम् हवामहे सरस्वती सरयुः सिन्धुरोर्मिभिर्महो महीरवसायन्तु वक्षणीः देवी रावो मातरः सूदयित्वो घृतवत्पयो मधुमन्नो अर्चत उत माता बृहद्दिवा शृणोतु न स्पष्टा देवेभिर्जनिभिः पितावचाः ऋभुक्षा वाजो रथस्पतिर्भगो रण्वः शंसः शशमानस्य पातु नः रण्वः सन्द्रष्टो विदुमाङ्गिवक्षयो भद्रा रुद्राणाम् मरुतामुपस्तुतिः गोभिष्याम यशसो जनेष्वा सदा देवास इडया सचेमहि याम्येतिजम् मरुत इन्द्रदेवा अददात वरुणमित्रयूयम् ताम् वेपयतपयसेवधेनुम् कुविद्गिरो अधिरथेवहाथ कुविदङ्गप्रति यथा आजिनस्य नः सजात्यस्य मरुतो बुबोऽथ नाभायत्र प्रथमम् सन्नसामहे तत्प्रजावित्वमदितिर्दधातु नः ते हिद्यावा पृथिवी मातरा मही देवी देवाञ्जन्मना यज्ञिये इतः उभे विभृत उभयम् भरेमभिः पुरोरेतांसि पितृभिश्च सिञ्चतः विशाहोत्रा विश्वमश्नोति वार्यम् बृहस्पतिररमतिः पनीयसे ग्रावायत्र मधुषु दुच्यते बृहदवे एव छन्दमतिभिर्मनीषिणाः एवा कविस्तु वीरवाङ्कृतज्ञाद्रविणस्युर्द्रविणसश्चकारः मुक्थे विरत्रमतिभिश्च विप्रोपीपयद्गयो दिव्यानि जन्म एवाप्रते सूनुरविवृधत्वो विश्व आदित्या अदिते मनीषी ईशानासो नरो अमर्त्येनास्ता विजनो दिव्योगयेन अग्निरिन्द्रो वरुणो मित्रो अर्यमा वायुः पूषा सरस्वती सजोषसः
आदित्या विष्णुर्मरुतस्वर्बृहत् सोमो रुद्रो अदितिर्ब्रह्मणस्पतिः इन्द्राग्ने रुद्रहत्येषु सत्पदे मिथो इन्द्रानातन्वा आसमोकसा अन्तरिक्षम् मह्यावप्रुरोजसा सोमो कृतश्रीर्महिमानमीरयन् तेषाम् हि मह्ना महतामनर्पणाम् स्तोमाङ्गियर्मृगज्ञानतावृथाम् ये अप्सववर्णवञ्चित्रराजसस्तेनो रासन्ताम् महये सुमित्र्याः स्वर्णरमन्तरिक्षाणि रोचनाद्या वा भूमेः पृथिवीम् स्कम्भुरोजसा वृक्षा इव महयन्तः सुरातयो देवास्तवन्ते मनुषाय सूरयाः मित्राय शिक्षवरुणाय दाशुषेया सम्राजा मनसा न प्रयुच्छतः ययोर्थामधर्मणा रोचते बृहत्ययोरुभे रोदसीनादसीवृतौ यागौर्वर्तनिम् पर्येति निष्कृतम् पयोदुहानावृतनीरभारताः सा प्रब्रुवाणा वरुणाय दाशुषे देवेभ्यो दाशद्धविषा विवस्वते दिवक्षसो अग्निजिह्वारतावृधस्य योनिम् विमृशन्त आसते याम् स्कभित्या अवाचक्रुरोजसा यज्ञम् जरित्वे तन्वीमामृजुः परीक्षिताः पितराः पूर्वजा परीतस्य योनाक्षयतः समोकसा त्या वा पृथिवी वरुणाय संव्रते कृतपद्मयो महिषाय पिन्वतः पर्जन्यावाताः वृषभापुरीषिणेन्द्रवायो वरुणो मित्रो अर्यमा देवाम् आदित्याम् अतिसिंहवामहे ये पार्थिवासो दिव्यासो अप्सुये त्वष्टाहारम् वायुमृहभोज ओहते दैव्याहोतारा उषसम् स्वस्तये बृहस्पतिम् रुद्रकालम् सुमेधसमिन्द्रियम् सोमम् धनसा उभीमहे ब्रह्मकामश्वम् जनयन्त ओषधीर्वनस्पतेन् पृथिवीम् पर्वताम् अपः सूर्यम् दिवि रोहयन्तः सुदानवहार्या व्रता विसृजन्तो अधिक्षमे भुज्यमम् हसः पिपृथो निरश्विनाश्यामम् पुत्रम् भद्रिमत्या अजिन्वतम् अमत्युवम् विमदायो अथुर्युवम् व्यष्णाप्पाम् विश्वकायावसृजतः आवेरवेतन्यतुरेकपादजो दिवो धर्ता सिन्धुरापः समुद्र्याः विश्वे देवासः शृण्वन्वचांसि मे सरस्वती सहसेभिः पुरन्ध्या विश्वे देवाः सहसेभिः पुरन्ध्या मनोर्यजत्रा अमृताः रातिशाचो अभिषाचस्वर्मितः स्वा अर्गिरो ब्रह्मसूक्तम् जुषेरत देवान् वसिष्ठो अमृतान्वन्दे ये विश्वा भुवनाभिप्रतस्थो तेनो रासन्तामुरुगाय मध्य यूयम् पादस्वस्तिभिः सदा नः देवान् हुवे बृहच्छ्रवसस्वस्तये ज्योतिष्कृतो अध्वरस्य प्रचेतसः देवावृतः प्रतरम् विश्ववेदस इन्द्रज्येष्ठासो अमृतारुतावृताः इन्द्रप्रसूता वरुणप्रशिष्टा ये सूर्यस्य ज्योतिषो भागमादशो मरुद्गणे वृजने मन्मथे महिमागो ने यज्ञम् जनयन्त सूरयाः इन्द्रो वसुभिः परिपातु नो वयमादित्यैर्नो अतिशर्म यच्छतु रुद्रो रुद्रेभिर्देवो मृडयाति न स्पष्टाः नोऽग्नाभिः सुविदाय जिन्वतु अदितिर्द्या वा पृथिवी ऋतम् महदिन्द्रा विष्णोः मरुतः सर्बृहत् देवाम् आदित्याम् अपसे हवामहे वसून् रुद्रान् सवितारम् सुदंससम् सरस्वान्धेभिर्वरुणो धृतौ व्रतः पूषा विष्णुर्महिमा वायुरश्विनाः ब्रह्मकृतो अमृता विश्ववेदसः शर्मणोऽयम् सन्त्रिवरोधमम् हसः वृषा यज्ञो वृषणः सन्तु यज्ञिया वृषणो देवा वृषणो विश्रुताः वृषणाद्या वा पृथिवी ऋतावरी वृषाः पर्जन्यो वृषणो वृषस्तुवाः अग्नेशो मा वृषणा पादसातये पुरुप्रशस्ता वृषणा उपब्रुवे यावे जिरे वृषणो देवयज्ञजाता नः शर्मत्रिवरोधम् वियम् सतः धृतव्रताः क्षत्रियाः यज्ञनिष्कृतो बृहद्दिवा अध्वराणामभिश्रियाः
अग्निहोतारतसापो अद्रुहोपो असृजन्ननुवृत्रतोर्ये द्यावा पृथिवे जनयन्नभिव्रतापौषधेर्पनिनानि यज्ञियाः अन्तरिक्षम् स्वारावप्रुरोतदेवशम् देवासस्तन्वेनिमामृजुः धर्तारो दिवर्भवः स्वहस्ताः वातावर्धन्यामहिषस्य तन्यतोः आपौषधे प्रतिरन्तु नो गिरोभगो रातिर्वाजिनो यन्तु मेहवम् समुद्रः सिन्धूरजोः अन्तरिक्षमजवेकवात्तन इत्तुरर्णवः अहिर्बुद्ध्यः शृणवद्गतांसि मे विश्वे देवास उत सूरयो मम स्यामवो मनवो देववेदये प्राञ्चन्नो यज्ञम् प्रणयत साधुया आदित्या रुद्रावसवः सुदानव इमा ब्रह्मशस्यमानानि जिन्मद दैव्या होतारा प्रथमा पुरोहितऋतस्य पन्थामन्वेमि साधुजा क्षेत्रस्य पतिम् प्रतिवेशमीमहे विश्वान् देवाङ्गप्रयुच्छतः वसिष्ठासः पितृवद्वाचमकृतदेवाम् क्रीडानाऋषिवत्सस्तये प्रीता इव ज्ञातयः काममेत्यास्मे देवासो मधूनुतामसो देवान् वसिष्ठो अमृतान् वन्दे ये विश्वाभुवनाभिप्रदस्थो तेनो रासन्तामुरुगाय मध्ययूयम् वातस्वस्तिभिः सदा नः इमाम् धियम् सप्तशीर्ष्णीम् पितानर्तप्रजाताम् बृहदेव विन्दत तुरीयम् स्विज्जनयद्विष्पजन्यो यास्य उक्थमिन्द्राय शंसन् ऋतम् शंसन्त ऋजुदीत्यानादिवस्पुत्रासो असुरस्य वीराः विप्रम् पदमङ्गिरसो दधानायज्ञस्य धाम प्रथमम् अनन्द हंसैरिव सखिभिर्वावदद्भिरश्मन्मयायिनः नाभ्यस्यन् बृहस्पतिरभिकनिक्रदद्गा उत प्रास्तौदुच्च विद्वाङ्गगायत अवोद्वाभ्याम् पर एकयागा गुहातिष्ठन् तेरस्य सेतौः बृहस्पतिस्तमसि ज्योतिरिच्छन्नु दुस्राः कर्मे तिस्रावाः विभिद्यापुरम् शयथेमपाजेन्निस्त्रीणि साकमुदधेरकृन्दत बृहस्पतिरुषसंसूर्यङ्गामर्कम् विवेदस्तनयन्निपत्यौः इन्द्रो बलम् रक्षितारन्दुघानाम् करेणेव विचकर्तारवेण स्वेदाञ्जिभिराशिनमिच्छमानो रोदयत्प्रणिमागा अमुष्णात् स एम् सत्येभिः सखिभिः शुचद्भिर्गोधाय संविधनसैरदग्धः ब्रह्मणस्पतिर्वृषभिर्वराहैर्घर्मस्वेदेभिर्द्रविणम् जानट ते सत्येन मनसा गोपतिङ्गा इयानास इषणयन्त जीभिः बृहस्पतिर्मिथो अपद्यपे विरुदुश्रियाः असृजतस्वयुग्भिः संवर्धयन्तो मतिभिः शिवाभिः सिंहविवनानदतम् सदस्थे बृहस्पतिम् वृषणम् शूरसादौ परे परे अनुमदेव जिष्णुम् यदा वाजमसरद्विश्वरूपमाद्यावरुक्षदुत्तराणि सत्ता बृहस्पतिम् वृषणम् वर्धयन्तो नानासन्तो बिभ्रतो ज्योतिरासा सत्यामाशिषम् कृणुतावजोयैरिञ्चिध्यवधस्वेभिरेवैः पश्चामृथो अपभवन्तु विश्वास्तत्रोदसे शृणुतम् विश्वमिन्द्रे इन्द्रो मह्नामहतो अर्णवस्य विभोर्थानमभिनदर्बुदस्य अहन्न हिमरिणात् सप्तसिन्धोम् देवैर्द्याः वा पृथिवे प्रावतन्नः उदप्रुतो नवयो रक्षमाणा वावदतो अभ्रियस्येव घोषाः गिरिभ्रजो नोर्मयो मदन्तो बृहस्पतिमभ्या अर्का अनामन्न सङ्गोभिराङ्गिरसो न क्षमाणो भव इवेदर्यमणन्निनाय जने मित्रो न दम्पते अनग्नि बृहस्पते वाजयाशोऽङ्घ्रिवाजौ साध्वर्या अतिथिने ऋषिराः स्पार्हाः सुवर्णाः अनवद्यरूपाः बृहस्पतिः पर्वतेभ्यो वितोर्या निर्गाओपेयवमिव स्थिविभ्याः आपृषायन्मधुनर्दस्य योनिमवक्षिपन्नर्कपुल्काभिमत्योः बृहस्पतिरुद्धरन्नश्मनो गाभूम्याः उद्देव विद्पदम् बिभेद अपज्योतिषादमो अन्तरिक्षादुद्रः शीपालमिव वात आयत्
बृहस्पतिरनुदृश्या बलस्याभ्रमिव वातः चक्र आगाः यदा बलस्य पीयतोजसुम्भेत् बृहस्पतिरग्नितपोभिरर्कैः तद्भिर्न जिह्वा परिविष्टमाददाविर्निधेङ्ग्रकृणोतु श्रियाणाम् बृहस्पतिरमदहित्यदासान्नामस्वरीणाम् सदने गुहायत् आण्डेव भित्त्वा च पुनस्य गर्भमुदु श्रियाः पर्वतस्यत्मनायत् अश्नाभिनद्धम् मधुपर्यपश्यन्मत्स्यन्नदीन उदनिक्षियन्तम् निष्टज्ज भारतमसन्न वृक्षात् बृहस्पतिर्विरवेणा विकृत्य सोषामविन्दत्सस्वा अश्वो अग्निंसो अर्केण विपबाधेतमांसि बृहस्पतिर्गोपपुषो बलस्य निर्मच्चानन्दपर्वणो जभार इमेव पर्णामुषितावनानि बृहस्पतिना कृपयद्बलोगाः अनानुकृत्यम पुनश्च कारयात् शौर्यामासामिध उच्चरातः अभिष्यावन्नकृतनेभिरश्वन्नक्षत्रेभिः पितरोद्यामविंशन् रात्र्यान्तमो अदधुर्ज्योतिरहन् बृहस्पतिर्भिनदद्रिम् विदद्गाः इयमकर्म नमो अप्रियाय यः पूर्वेरन्वानो न वेदि बृहस्पतिः स हि गोभिः स्वो अश्वैः स वीरेभिः सर्भिर्नोपयोधात् भद्रा अग्नेर्वध्र्यश्वस्य सन्दृशो वामे प्रणीति सुरणामुपेतयः यदीं सुमित्राविशो अग्र इन्धते कृतेनाहुतो जरतेदविद्युदत् कृतमग्नेर्वध्र्यश्वस्य वर्धनम् कृतमन्नम् कृतम् रस्य मेदनम् कृतेनाहुत उर्वियाविव प्रथे सूर्य इव रोचते सर्पिरा आसुतिः यद्देवनुर्यदनेकम् सुमित्रः समीते अग्ने तदिदन्नवेयः सरेवच्छो दशगिरोजुषस्पसवाजम् दर्ढि स इह श्रवोदाः यन्वा पूर्वमीडितो वध्यश्वः समीधे अग्ने स इदञ्जुषस्व सनस्तिपा उदभवातनोपादात्रम् रक्षस्व यदिदन्ते अस्मे भवाद्युम्नीवाद्र्यश्वोदगोपामात्वा आतारेदभिमातिर्जनानाम् शूर इव धृष्णुश्च वनः सुमित्रः प्रणुवो चम्बाद्र्यश्वस्य नाम समज्र्या पर्वत्या आवसो निदासा वृत्राण्यार्या जिगेथ शूर इव धृष्णुश्च वनो जनानान्दमग्ने वृतनायोऽङ्ग्रभिष्याः दीर्घदन्तुर्बृहदुक्षायमग्निः सहस्रस्तरेः शतनीथरुग्भाः द्युमाञ्जुमत्सुदभिर्मृज्यमानः सुमित्रेषु वेदयो देवयत्सु त्वेधेनुः सुदुःखा जातवेदो सश्चतेव समनासवर्धुक त्वन्द्रभिर्दक्षिणावद्भिरग्ने सुमित्रेभिरिध्यसे देवयद्भिः देवाश्चित्ते अमृताः जातवेदो महिमानम् वाद्र्यश्वप्रवोचन् यत्संरक्षम् मानुषेर्विषहायन्त्वन्द्रभिरदयस्त्वावृथेभिः पितेव पुत्रमभिपरुपस्थे त्वामग्ने वध्यश्वः सपर्यन् षाढो अस्य समिधञ्यविष्ठोदपूर्वाङ्गमनोर्व्रातश्चित् शश्वदग्निर्वध्यश्वस्य शत्रोर्भिर्दिगाय सुतसो ममद्भिः समनञ्चिदहश्चित्रभानो बहुराधन्तमभिनदृतश्चित् अयमग्निर्वध्यश्वस्य वृत्रः स नगात् प्रेद्धो नमसोपभाग्याः स नो अजामेन् कृतभाविजामेनभितिष्ठशब्दतो वाद्र्यश्व इमाम् मे अग्ने समिधञ्जुषस्वेणस्पदे प्रतिहर्या कृताजेम् वर्ष्मन् पृथिव्याः सुदिनत्वे अह्नाः मूर्धो भव सुक्रतो देवयज्ञा आदेवानामग्रया वेहयाः तुनराशंसो विश्वरूपेभिरश्मैः ऋतस्य प्रधानमसामियेजो देवेभ्यो देवतमः सुषोदत् शश्वत्तममेकते भूत्याय विष्मन्तो मनुष्यासो अग्निम् महिष्ठैरश्वैः सुवृतारथेना देवान् वक्षिनिषदेहहोताः विप्रसतान् देवजुष्टन्तिरश्चा दीर्घम् द्राग्मासुरविभूत्वस्मे अहेरता मनसा देव बर्हिरिन्द्रज्येष्ठामुषतो यक्षिदेवान् निपो वासानुस्पृशता बलीय पृथिव्या वामात्रया विश्रयध्वम् उषतेर्द्वाहारो महिना महद्भिर्देवम् रथम् रथयुर्धारयध्वम् देवे दिवो दुहितराः सुशिल्पे उषासा नक्ताः सततान्योनौ
आवाहन् देवास उशते उशन्त पुरौसे एदन्तु सुभगे उपस्थे ऊर्ध्वोऽग्रावा बृहदग्निः समिद्धः प्रियाधामान्यजितेरुपस्थे पुरोहिता वृत्विजा यज्ञे अस्मिन् विदुष्टराद्रविणमाजदेथाम् तिस्रो देवेर्बर्हिरिदम्बरे यासे एतदक्रमावस्योनम् मनुष्वत्यज्ञम् सुहिता हवीम् शीला देवे कृतपदे जुषन्त देवत्पष्टर्यज्ञजारुत्तमा नट्यरङ्गिरसा बभवः सजाभूः स देवानाम् पात उपप्रविद्वानुषन्यक्षेत्रविनोदः सुरत्नाः वनस्पतेरशनयाः नियूयाः देवानाम् पात उपवक्षिविद्वान् सदादिदेवः कृणवद्धवेंश्यवतान् द्यावा पृथिवे हवम् मे आग्नेः वरुणविष्टयेन इन्द्रम् दिवो मरुतो अन्तरिक्षात् सीदन्तु बर्हिर्विश्वाय यत्रा स्वाहा देवा अमृताः मादयन्ताम् बृहस्पते प्रथमम् वाचो अग्रयत्रैरतनापथे जन्ददानाः यदेषाम् श्रेष्ठम् यदरिप्रमासेत्प्रेणा तदेषाम् निहितम् गुहाभिः सक्तुमिवतितमुना पुनन्तो यत्र धीरामनसा वाचमक्रत अत्र सखायः सख्यानि जानते भद्रेषाम् लक्ष्मीर्निहिताधिवाचै यज्ञेन वाचः पदवीयमायन्तामन्दविन्दम् दृशु प्रविष्टाम् तामाभृत्याभ्यदतुः पुरुत्राताम् सप्तरेफा अभिसन्दमन्ते उदत्पः पश्यन्नदर्शवाचमुदत्पः शृण्वन्न शृणोत्येना उतोत्तस्मै तन्दा अम्बिशस्त्रे जाये पपत्य उशती सुवासाः उतत्तम् सख्ये स्थिरपेतमाहुर्नैनम् हिन्वन्त्यपि वाजिनेषु अथेन्द्राचरति माजयैषवाचम् शुश्रुवाम् अफलापपुष्पाम् यस्तित्याज सजीवितम् सखायन्न तस्य वाच्यविभागो अस्ति यदीम् शृणोत्यरकम् शृणोति न हि प्रवेदसुकृतस्य पन्थाम् अक्षण्वन्तः कर्णवन्तः सखायो मनोजवेश्वसमा बभूवुः आगर्घ्रास उपगर्क्षास उत्वेष्टदा इव स्नात्वा उत्वेददृश्ये हृदा तष्टेषु मनसो जवेषु यत्ब्राह्मणाः संयजन्ते सखायः अत्राहत्वम् विजहुर्वेद्याभिरोह ब्रह्माणो विचरन्त्युत्वे इमे येनार्वाङ्गपदश्चरन्ति न ब्राह्मणासो न सुते करासः त एते वाचमभिपद्य पापया आसिरेस्तन्त्रम् तन्वते अप्रजग्नयः सर्वे नन्दन्ति यशसा गतेन सभासाहेन सख्या सखायः किल्बिषस्प्रत्पितुषनिर्ह्येषामरम् हितो भवति वाजिनाय ऋजान्तः पोषमास्ते पुष्पान् गायत्रन्तो गायति षट्परेषु ब्रह्मात्तो वदति जातविद्याम् यज्ञस्य मात्राम् विमिमीत उद्वः इति अष्टमाष्टके द्वितीयोऽध्यायः।